सर्वेभ्यः नमः श्रीवर्धमानाय निर्धूतकलिलात्मने सालोकानां त्रिलोकानां यद्विद्यादर्पणायते। मम विषयः अस्ति लेखने संहिता योजकचिह्नं समासः इत्यादिषु अवधानम् इति। के बिन्दवः भविष्यन्ति अत्र? सर्वप्रथमं संहितायाः अभिप्रायः कः? संहिता क्या होती है? लेखने संहितायाः अवधानं कथं करणीयं, पुनश्च लेखने योजकचिह्नं कथं कुत्र कर्तव्यं न कर्तव्यं, अन्ते च लेखने समासानाम् अवधानम् इति चतुर्षु बिन्दुषु अत्र वयं चर्चां कुर्मः। सर्वप्रथमं संहितायाः अभिप्रायः। भवन्तः सर्वे जानन्ति खलु? वदन्तु एकवारं। संहिता इति पदस्य को अर्थः? साधु। को अर्थः अस्य? वर्णानाम् अतिशयितः सन्निहितः सन्निधिः संहिता संज्ञस्य। साधु। अत्र परः इति शब्दस्य को अर्थः? पश्यतु, सन्निकर्षस्य अर्थः सन्निधि, सानिध्यं, सामीप्यं, समीपता वा, किन्तु परः इत्यस्य को अर्थः? परः इत्यस्य अर्थः अस्ति अत्यन्तं, प्रकृष्टं वा, अधिकम्, अत्यन्तं वा इति। वर्णानाम् आतिशय सानिध्यं संहिता भवति, अर्थात द्वयोः वर्णयोः उच्चारणम् आतिशय सान्निध्येन इमीडिएटली वन आफ्टर अनदर क्रियते चेत् तयोः वर्णयोः मध्ये विद्यमानस्य सान्निध्यस्य निर्देशः संहिता संज्ञा क्रियते। सारल्येन वक्तुं शक्नुमः वर्णयोः वर्णानां सन्निकर्षः समीपता संहिता उच्यते। पश्यतु, सामीप्यम् इत्यस्य को अर्थः? अत्र गुरुजी कितनी अधिकता, कितनी समीपता? अत्र समीपता इति पदस्य को अर्थः? तर्हि उच्यते यत्र द्वयोः वर्णयोः उच्चारणयोः मध्ये अर्धमात्रायाः एव व्यवधानं विद्यते, है ना, इति मानकम् अस्ति। किम्? अर्धमात्राया एव व्यवधानं विद्यते। क्यों ऐसा? क्यों? यतः तस्मात् न्यूनं व्यवधानं नैव शक्यं, तत्र संहिता अस्ति इति उच्यते। यथा एकम् उदाहरणं पश्यामः। रामः इति पदम् अस्ति। रकारात् परम् आ, अकारात् परं म, मकारात् परम् अ, आत् परं विसर्गः। तर्हि एतत् सर्वं संहिता अस्ति, अत्र सामीप्ये अस्ति इति वक्तुं शक्नुमः, है ना। तर्हि पुनः संहिता तथा संधि, गुरुजी संधि शब्द भी आता है, संहिता अपि भवति। तर्हि द्वयोः कः अर्थः अथवा कः भेदः? तर्हि वयं वक्तुं शक्नुमः वर्णानाम् अतिशयितः सन्निधि संहिता, किन्तु संहितया वर्णेषु जायमानं परिवर्तनं संधिः उच्यते, है ना। अर्थात वर्णानाम अतिशयितः सन्निधिः, वर्ण जब एक साथ निकट आते हैं तो संहिता कहलाती, लेकिन जब दो वर्ण एक साथ पास में आए, जैसे रामा और ईश अलग अलग थे, लेकिन दोनों को जैसे संहिता में लाए तो एक परिवर्तन हो गया, बस इसी को ही हम क्या कहते हैं? संधि। शास्त्रेषु संधि पदस्य प्रयोगः नास्ति, प्रायः संहिता पदस्य एव प्रयोगः वर्तते। संहिता संहिता इति। तर्हि रमा ईशः रमेश, अत्र आ ई इत्री संधि अस्ति। संहिता होने पर जो वर्णों में परिवर्तन हो गया, आ और ई द्वयोर मध्ये यत् परिवर्तनम् अस्ति तदेव अत्र संधि नाम्ना वयं जानीमः। संहितायाः प्रकाराः। शास्त्रेषु कति संहिताः सन्ति? 5 संहिताः सन्ति। स्वर संहिता, जिसको हम स्वर संधि भी बोलते हैं, प्रकृति भाव संहिता, प्रकृति भाव संधि, व्यंजन संहिता, व्यंजन संधि, विसर्ग संहिता, विसर्ग संधि, स्वादि संहिता अथवा सादि संधि
इतः परं संहिता संधि द्वयोः कृते वयं संधि शब्दमेव अत्र प्रयोगं कुर्मः, है न? पश्यतु, लेखने संहितायाः अवधानं कथं स्यात् इति एकवारं भवन्तः पश्यन्तु। सरलता कुत्र अस्ति? विद्यालयेऽस्मिन् ममाप्येकश्छात्रोऽध्ययनरतम् अध्ययनं करोति, अत्र सरलता अस्ति। अथवा विद्यालये अस्मिन् मम अपि एकः छात्रः अध्ययनं करोति, कुत्र? नंबर 1 अथवा नंबर 2, द्वितीये अथवा प्रथमे? द्वितीये वाक्ये सरलता अस्ति। साधु। पुनः एकम् इतोपि वाक्यं, तथाप्यहम् इदानीम् आगन्तुम् अशक्नुवन् निवेदयितुम् इच्छामि यत्, अत्र सरलता अस्ति। अथवा तथापि अहम् इदानीम् आगन्तुम् अशक्नुवन् निवेदयितुम् इच्छामि यत् इति। कस्मिन्? प्रथमे वा द्वितीये? द्वितीये सरलता अस्ति। अनेन स्पष्टम् अस्ति यत् यत्र संधिः न क्रियते तत्र सारल्यम् अनुभूयते। अस्माकं लक्ष्यं सरलमानक संस्कृतम् अस्ति अथवा कठिनमानक संस्कृतम् अस्ति? सरलमानक। अहं यत् अनुवादं करिष्यामि तम् अनुवादं केवल विद्वांसः एव पठेयुः इति मम लक्ष्यम्, अथवा जनाः पठेयुः इति लक्ष्यम्? जनाः पठेयुः। अतः मम भाषा सरला स्यात् इति मम बुद्धौ स्यात्। यदि अहं कठिनं करिष्यामि चेत् न कोऽपि पठिष्यति। अतः सरलता कुत्र अस्ति? संधि करणे अथवा संधि न करणे? संधि न करणे सरलता अस्ति इति वयं ज्ञातुं शक्नुमः। संहितायाः मानकं किम्? अथवा संधि कहाँ करनी चाहिए, कहाँ नहीं करनी चाहिए, अस्मिन् विषये अस्माकं पाणिनीयः किं वदन्ति अथवा शास्त्रं किं वदति, अत्र मानकं किम् अस्ति, अस्मिन् विषये उच्यते एका कारिका, है ना? सर्वे जानन्ति खलु? एकवारम् उच्चारयामः। वदन्तु। संहितैकपदे नित्या नित्या धातुपसर्गयोः नित्या समासे वाक्ये तु सा विवक्षामपेक्षते इति। संहिता इति पदस्य अत्र संधिरेव ज्ञातव्यम्। कुत्र अर्थं पश्यन्तु। निम्नलिखित स्थानेषु संहिता अनिवार्य रूपेण स्यात् त्रिषु स्थानेषु। कुत्र कुत्र? संहितेकपदे नित्या, एकस्मिन् पदे संहिता अवश्यमेव स्यात्। रामाणाम् इति लेखनीयम् अस्ति चेत् रामाणाम्, तत्र कुत्रापि विच्छेदः न स्यात्। राम पुनः नाम इति न कर्तुं शक्नुमः, एकपदम् अस्ति। रघुवंशम् इति लिखामः तर्हि रघुवंशम्, है ना? अत्र एकेव पदे अस्ति, अत्र वयं विच्छेदम् अथवा संधि संहिता विभेदः कर्तुं न शक्नुमः। तर्हि एकपदे पुनः धातुपसर्गयोः मध्ये संहिता अवश्यं स्यात्। यथा वयं परय्यः तत्र दृष्टवान्, प्रतिगच्छति, अनुगच्छति, है ना? अत्र वयं किमपि विभेदं कर्तुं न शक्नुमः, संहितया एव लिखितव्यम् अत्र। तर्हि धातुपसर्गयोः, अग्रे उपसर्गः अस्ति, अग्रे धातुः अस्ति, तर्हि द्वयोर्मध्ये संहिता वर्तते एव, है ना? अथवा संधि वर्तते एव, तत्र भेदः कर्तुं न शक्नुमः। पुनश्च समासेपि संधि न भवति, तत्र समासेपि संहिता भवति, है ना? संहिता भवति, संधि भवत्येव इति। किन्तु वाक्ये तु प्रयोक्ता संधि कार्यं कर्तुं स्वतन्त्रः इति अत्र ध्यातव्यम्। एकपदे धातुपसर्गयोः मध्ये पुनः समासे संधिः अथवा संहिता अनिवार्या, किन्तु यदि वाक्ये किमपि कुर्मः चेत् विवक्षाम् अपेक्षते। कस्य विवेक्षां? वक्तुः विवेक्षा, जो बोलने वाला है उसकी अपेक्षा है। वो चाहे तो संधि का प्रयोग करे, वो न चाहे तो न करे। अतः संहिता करणीया न वा इति वक्ता स्वेच्छया निर्धारयेत्। संधि करे या न करे इति अत्र वक्ता एव अत्र प्रमाणम् अस्ति। अस्तु,
एवमेव अत्र तदेव एकस्मिन् पद्ये एकपदे कथं भवति इति अत्र पुनः अहं लिखितवान्, तत्र भवन्तः स्लैड् प्राप्स्यन्ति चेत् विस्तरेण ज्ञास्यन्ति। पश्यतु, प्राथमिकस्तरे सन्धिः करणीय न वा इति इदानीं प्रश्नः जागर्ति। तर्हि उत्तरं किं? प्राथमिकस्तरे सन्धिः न करणीया, है न? प्राथमिकस्तरे इदानीं यत् अत्र वयम् अनुवादकार्यं करिष्यामः तत्र अस्माकं प्राथमिकस्तरमेव अस्ति। तर्हि अत्र सन्धिः अपेक्षते न वा इति, तर्हि प्राथमिकस्तरे सन्धिः न करणीयः, सन्धि नहीं करना है, जबरदस्ती सन्धि नहीं करना है, तत्र ध्यातव्यम्। किमर्थं? सन्धिरहिता शैली सारल्यस्य कारणं, यत्र सन्धि न भवति, इदानीम् अहम् उदाहरणद्वयम् अत्र दत्तवान्। तत्र वयं दृष्टवन्तः यत् यत्र सन्धिः नासीत् तत्र सारल्यम् आसीत्, यत्र सन्धिः आसीत् तत्र किञ्चित् काठिन्यम् अस्माभिः अनुभूतम्। अतः एव सन्धिरहिता शैली सारल्यस्य कारणम् अस्ति। पुनः एतदपि कारणम् अस्ति, ये सन्धिं न जानन्ति तेपि पठने संभाषणे वा प्रवृत्तः स्युः एव। एवं तु नास्ति ये सन्धिं न जानन्ति ते संस्कृतमपि भाषितुं न शक्नुवन्ति, तथा तु नास्ति। अनेन ज्ञायते अथ अस्माकम् एकः समूहः अस्ति यः खलु सन्धि समासादि न जानाति तथापि संस्कृतं सम्यक् जानाति। अनेन स्पष्टं भवति यत् तत्र सन्धि नास्ति तथापि ते पठने तथापि ते संभाषणे समर्थाः भवन्ति। अतः एव वयं वक्तुं शक्नुमः यत् सन्धिः नापेक्षते। पुनः एकं किं शोधनेन इतोपि एकं तथ्यम् आगतं, संस्कृतं कठिनम् इति यत् दोषापवादः अस्माकं शिरसि अस्ति तस्य एकं मूलभूतकारणमस्ति सन्धिसमासादीनाम् आधिक्यम्। यदि वयं लिखामः सन्धिसमासादिकम् आधिक्येन यदि वयं लिखामः तर्हि तत्र संस्कृतं कठिनं भवति, तत्र संस्कृतस्य काठिन्यम् अनुभूयते। अतः एव एतत् सर्वं कारणमस्ति। पुनः सर्वत्र सन्धिः करणीयम् एव इति ये वदन्ति, है न, यथा केचन वदन्ति विद्वांसः यत् सर्वत्र सन्धिः स्यादेव, किन्तु तेपि यदा संभाषणं कुर्वन्ति तर्हि तेषां संभाषणेपि ते तं नियमं न अनुसरन्ति, है न। अतः एव वयं वक्तुं शक्नुमः। पुनः अन्तिमः अत्र निर्णयः अस्ति, किं नैर्भर्यम् आग्रहो वा दोषरहित भाषायै स्यात् न तो संधि समासादीनां प्रयोगाय। अरे गुरुजी, संधि का उपयोग तो करना ही है, समास का उपयोग करना ही है, ऐसा आग्रह नहीं हो, उससे अच्छा है कि ये आग्रह हो कि साहब दोष रहित भाषा मुझे प्रयोग करनी। अतएव अत्र वयं संक्षिप्तेन वक्तुं शक्नुमः यत् दोष रहित भाषायै अस्माकम् आग्रहः स्यात् न तो संधि समासादीनां प्रयोगाय अस्माकम् आग्रहः। पुनः यदि वयं सरल भाषया लिखामः चेत् प्रायः अधिकाः जनाः ज्ञास्यन्ति भवताम् अभिप्रायं, किञ्चित् काठिन्येन लिखति न चेत् न कोऽपि तत्र ज्ञास्यति, केचन एव तत्र अभिप्रायं ज्ञास्यन्ति। तर्हि प्राथमिक स्तरे संधि कुत्रापि न करणीयः वा इति अत्र प्रश्नः उदेति। तो गुरुजी, क्या फिर संधि हम इस स्तर पर कहीं पर भी नहीं करें? तर्हि तस्य उत्तरम् अस्ति, किं भो, कथं न करिष्यति? यत्र अप्रयत्नेन संधि क्रियते तत्र संधियुक्तः शब्दः तथैव प्रयोक्तव्यः। किम् अप्रयत्नेन, है ना, यत्र अधिकः श्रमः अथवा अधिकं सूत्रं न अत्र उपयुज्यते, सारल्येनैव यत्र भवति तत्र संधिः प्रयोक्तव्यः खलु। कथं? यथा नास्ति संधि अस्ति खलु, है ना, तथापि, कोऽपि, तत्रैव, तथैव, मास्तु मास्तु, नावश्यकं, नैव, एवमेव इत्यादयः। पुनः इत्यपि, तन्नाम, इत्युक्ते, इत्येवं, कदाचिदपि
कदाचिदेव क्वचिदेव इदानीमेव पश्यतु अत्र सर्वत्र सन्धिः अस्ति किन्तु सहजतया अत्र सन्धिः अस्ति एतस्य कृते किमपि प्रयत्नः अस्माभिः न विधीयते सामान्यतया संभाषणेऽपि एतानि वाक्यानि अथवा एतानि पदानि आगच्छन्त्येव अतः प्रथमः नियमः सन्धेः किं यत्र अयत्नेन अप्रयत्नेन सन्धि क्रियते तत्र अस्माभिः सन्धि अवश्यः करणीयः स्पष्टं पुनश्च वाक्ये तु सा पुनः वाक्ये किं कुर्मः सम्पूर्णवाक्ये किं कुर्मः तर्हि पुनः तदेव आगच्छति किं वदतु वाक्यमेतत् वाक्ये तु पुनः वदन्तु एकवारं वाक्ये तु सा अस्मात् कालांशात् एतत् वाक्यं स्मर्तव्यमेव किं यदा यदा भवतां कृते संधिकरणाय बुद्धिरागच्छति खलु अत्र तो संधि स्यादेव अरे ये विसर्ग को मैं र बना दूं क्या इस विसर्ग को ओ कर दूं क्या तस्मिन् समये वाक्यम् एतत् बुद्धौ झटिति आगच्छेत् किं वाक्ये तु सा विवक्षाम् अपेक्षते सा इति पदेन किम् अत्र संहिता साधु सा इति पदेन संहिता संहिता इत्यस्य अपरं नाम किं संधि अर्थात वाक्य में संधि मेरे पे डिपेंड है मैं करूं तो भी ठीक मैं नहीं करूं तो भी ठीक अगर मैं बिना संधि का प्रयोग करता हूं तो भी बिल्कुल राइट है गलत नहीं है अतः निसंकोचेन भवतां संधि रहित वाक्यस्य प्रयोगं कर्तुं शक्नोति इति यथा अत्र वयं द्रष्टुं शक्नुमः बालः ग्रन्थं पठति अत्र संधि नास्ति पूर्वस्मिन् वाक्ये किन्तु बालः ग्रन्थं पठति अत्र क्वचित् संहिता अस्ति क्वचित् संहिता नास्ति पश्यतु बालः ग्रन्थं पठति अत्र संधि नास्ति अत्र संधि अत्र कुत्रापि संधि नास्ति किन्तु अत्र संधि अस्ति अत्र संधि नास्ति तर्हि अस्मिन् वाक्ये क्वचित् संधि भवेत् क्वचित् संधि न भवेत् आप पूछ सकते हैं गुरुजी यहाँ पर भी हम ग्रंथम लिख सकते थे मेरी इच्छा थी कि मैं इसको ग्रंथम लिखूं किंतु तथा नास्ति अस्मिन् विषये हम अग्रे नियमं वदामि किमस्ति है ना अत्र तु नियमः अस्ति खलु है ना बालः अत्र विसर्गस्य ओत्वं भवितुम् अर्हति किन्तु अत्र न अस्माभिः कृतं तर्हि प्रथमे वाक्ये बालः ग्रन्थं पठति पुनः द्वितीय वाक्ये बालः ग्रन्थं पठति क्वचित् संहिता भवति क्वचित् संहिता न भवति इत्यस्य उदाहरणम् अस्ति अस्माकं द्वितीयं वाक्यं पुनः पक्षद्वयं भवति अनेन इतोपि स्पष्टं भविष्यति पक्षद्वयं भवति वाक्यसंस्कारपक्षः पुनः पदसंस्कारपक्षः ध्यानेन शृण्वन्तु इदानीं वाक्यसंस्कारपक्षः किं भवति वाक्यघटकभूतानि कति पदानि सन्ति इति निश्चित्य अग्रिमं पदं परिशील्य पूर्वपदं संस्क्रियते किं वाक्यघटकभूतानि कति पदानि सन्ति इति निश्चित्य अग्रिमं पदं परिशील्य यथा बालः ग्रन्थं तर्हि यः लिखति तस्य मनसि ग्रन्थम् इति पदमपि वर्तते बुद्धौ तद्दृष्ट्या सः बालः इति पदस्यापि संस्कारं करोति खलु तर्हि यदि संस्कारं करोति तर्हि तस्य संस्कारे बालः इत्यस्य स्थाने बालो इत्यपि वक्तुं शक्नोति वाक्यसंस्कारपक्षे तद् भवति अतः तत्र संहितादिकं दृष्ट्वा सन्धिकार्यादिकं क्रियते किन्तु एकं भवति पदसंस्कारपक्षः पदसंस्कारपक्षः अत्र किं भवति भो प्रक्रियायाम् अवलंब्य एकैकं पदं पार्थक्येन संस्क्रियते इसमें एक दूसरे पदों का कोई संबंध नहीं होता हर पद अपने आप में एक स्वतंत्र होता है और उसकी स्वतंत्रता से ही उस पद को लिखा जाता है अतएव पदं पार्थक्येन संस्कृते प्रत्येकं पदं पार्थक्येन संस्कृते तद् पदसंस्कारः पुनः सर्वेषां पदानाम् अग्रिमं पदं परिशील्य यदि क्रियते संस्कारः तर्हि वाक्यसंस्कारः भवति उदाहरणं पश्यामि यथा रामो गृहं गच्छति इति मम मनसि पूर्वमेव आसीत् है ना मैं राम के बाद गृह शब्द बोलूंगा इसलिए मैंने रामो इति पदस्य प्रयोगं हम कृतवान्
रामो इति। किन्तु पदसंस्कार पक्षे किं भवति? रामः गृहं गच्छति। जब मैंने रामः लिखा तब मेरे दिमाग में गृहं नहीं था, और जब मैंने गृहं लिखा तब मेरे दिमाग में गच्छति नहीं था। प्रत्येकं पदस्य अत्र संस्कारो भवति, अतः पदसंस्कारपक्षः अत्र उच्यते। इदानीं लोकव्यवहारे कः पक्षः अनुसरणीयः? गुरुजी, वाक्यसंस्कारपक्षः अनुसरणीयः अथवा पदसंस्कारपक्षः अनुसरणीयः इति मनसि प्रश्नः आयाति। तर्हि उत्तरं किं स्यात्? उभयथा, है ना? कथं? नास्ति, मास्तु, तथैव इत्यादिषु पदेषु वाक्यसंस्कारपक्षः, सः अवदत् यत् इत्यादि पक्षेषु अथवा रामः गृहं गच्छति, अत्र पदसंस्कारपक्षः अस्ति। व्यवहारे, लोकव्यवहारे, लेखने वा भाषणे वा उभयथा, अर्थात द्वयोः पक्षयोः व्यवहारः अनुसरणीयः। नाहं वच्मि, अपि तु शास्त्रेषु अपि एतत् दृश्यते। अहं सिद्धांत कौमुद्याः उदाहरणं, पुनः माधवीय धातुवृत्त उदाहरणं, रघुवंशस्य मल्लिनाथस्य उदाहरणम् अत्र दत्तवान्। अत्र कुत्रचित् आचार्याः सन्धिं कृतवन्तः, कुत्रचित् सन्धिं न कृतवन्तः। कथम्? अत्र भवन्तः द्रष्टुं शक्नुवन्ति। पश्यतु, इको यणचि इत्यत्र भो आगच्छतु, इत्यत्र अचि इको यणचि इत्यत्र अचि इकः यण् स्याद् इत्यवगन्तव्यम्। पश्यतु, इत्यस्मिन्नेव वाक्ये आचार्याः वाक्यम् अपेक्षते, तत्र वाक्ये तु सा विवक्षाम् अपेक्षते इति। इको यणचि इत्यत्र, अत्र सन्धि कृता, है ना? अत्र सन्धि कृता, अत्र सन्धि न कृता। पश्यतु, पुनः अचि इकः, अत्रापि सन्धि न कृतः। एवं, है ना? किं वक्तव्यम् अत्र? अस्माकं नियमः किम् अस्ति? वाक्ये तु वदन्तु, किञ्चित् उच्चैः वदन्तु भो। वाक्ये तु इति, अर्थात वाक्ये तु स विवक्षाम् अपेक्षते। गुरुजी, जरूरी नहीं सब जगह हम करें विवक्षा, अत्र आचार्यस्य विवक्षा नास्ति, अतः न कृतवान् इति। एवमेव अन्यानि अपि उदाहरणानि सन्ति, भवन्तः द्रष्टुं शक्नुवन्ति। पुनः एवं वाक्ये अपि संधि करणीय एव इति यदि उच्यते, तर्हि कुछ लोग कहते हैं ना, गुरुजी वाक्य में तो हमें संधि करना ही चाहिए, तर्हि तदर्थं वाक्ये सा विवक्षाम् अपेक्षते इति नियमस्य उच्छेदः भवति खलु। यदि आप ऐसा करोगे तो हमारे इस नियम का, मानक का उच्छेद कर रहे हैं। एवं पुनः कुत्र संधि करणीय, संधि कुत्र करणीय, संधि कहाँ करनी चाहिए, तदत्र हम किंचित वदामि। कालस्य आवश्यकतां मनसि निधाय अध्येतॄणां क्लेशस्य निवारणाय संस्कृतं सरलम् इति भावस्य जागरणाय अयं संधि मार्गः आश्रयणीयः। बस, इतः परं न किमपि वच्मि। किं? कालस्य आवश्यकतां मनसि निधाय अयं समयः कठिन संस्कृत संभाषणस्य अस्ति अथवा सरल संस्कृत संभाषणस्य? सरल संस्कृतस्य। यदि संस्कृतस्य प्रचारं प्रसारं कर्तुम् इच्छति चेत् अयं कालः पुनः सतयुग् भवेत्, तर्हि कथं कर्तुं शक्नुमः? तदर्थं संस्कृत भाषा जनभाषा भवेत्, तर्हि तदर्थं संधि युक्त वाक्यं प्रयोक्तव्यम् अथवा संधि रहितं वाक्यं, संधि रहितम्। अतः कालस्य आवश्यकतां मनसि निधाय अध्येतॄणां क्लेशस्य निवारणाय, यः खलु अध्येता तस्य क्लेशस्य निवारणाय, पुनः संस्कृतं सरलम् इति भावस्य जागरणाय अयं मार्गः आश्रयणीयः। पुनः इतोपि महत्वपूर्णं वाक्यम् अत्र अहं लिखामि। शास्त्र विरुद्ध व्यवहार न उचितः। अहमपि न वदामि तदर्थं, भवन्तः अपि न तथा करिष्यन्ति, किन्तु शास्त्रकारैः एव दर्शिताः सरला मार्गाः अवश्यमेव अनुसरणीयाः।
कड़वी औषधि से भी रोग दूर होता है और मीठी गोली से भी रोग दूर होता है। बताइए कौन सी गोली खाना पसंद करेंगे? मीठी गोली। तथैव अस्माकं शास्त्रेषु संधि प्रयोक्तव्यः इत्यपि लिखितं, संधि न प्रयोक्तव्यम् इत्यपि लिखितं। तर्हि कः मार्गः अस्माभिरनुसरणीयः? संधि न प्रयोक्तव्यम्। किमर्थं? सा विवक्षाम् अपेक्षते इति। अस्तु, इदानीं संधौ अवधानम्। संधि में हमें क्या ध्यान देना है? इस चैप्टर को बस कुछ बातों पर हम ध्यान दे सकते हैं, स्पष्ट करते हैं। कुत्र कुत्र संधि अपेक्षते, अवश्यं करणीयमस्ति, तत्र कुत्र इति। मौनुस्वारः, अनुस्वर, मौनुस्वार इति आवश्यकम् अस्ति। कथम्? अनुस्वारात् स्वरे परे मकारः एव लेखनीय, न तु अनुस्वारः। एषः नियमः तु पालनीयः अस्माभिः अवश्यम्। सरल मानक संस्कृतेऽपि एषः नियमः अस्माभिः पालयितव्यः। स्पष्टं? सर्वे जानन्ति अस्य व्याख्या, अतः न वदामि, व्याख्यां जानन्ति। यथा सः फलं खादति, सः फलम् इच्छति। अग्रे इच्छति इत्यस्य इकारो वर्तते, अतः फलम् इति मकारः आगतः। खादति इति खकारो वर्तते, अतः फलम् अत्र अनुस्वारः आगतः। सर्वे जानन्ति नियमं, न अत्र वक्तव्यं किमपि। पुनः एषोऽपि नियमः अस्माभिः पालयितव्यः संधौ। किम्? अनुस्वारस्य यै परसवर्णः। अहं संधिं न पाठयामि, केवलम् अत्र सूचयामि के के तत्र संधयः पालनीयाः। अनुस्वारस्य पुरतः वर्गीय व्यञ्जनानि यवलाश्च यदा भवन्ति तदा सदृशः परसवर्णः लेखनीयः। कथम्? उदाहरणम्, अङ्गणम् इति अशुद्धम्, अङ्गणम् इत्येव शुद्धम्। सरल मानक संस्कृतेऽपि एतदेव अस्ति, यतोहि अत्र विकल्पः नास्ति खलु, है ना? अङ्गणम् इति लिखति चेत् अशुद्धम्, अङ्गणम् इत्येव सम्यक्। चञ्चुः लिखति चेत् अशुद्धं, चञ्चुः एव शुद्धम्। अंडम इति अशुद्धम, अंडम, है ना? डकारस्य टठ डडण आगच्छति। शान्तः लिखति चेत् अशुद्धं, न कदापि लेखनीयं, शान्त एव लेखनीयं। पंपा सरोवर, पंपा इति अशुद्धम्। अत्र सूत्रम् अस्माभिः पालनीयं। किं सूत्रम्? अनुस्वारस्य यै परसवर्णी इति। पुनः एकं सूत्रम् इतोपि अस्ति अस्मिन् प्रसंगे, वापदान्तस्य। वापदान्तस्य इत्युक्ते किम्? कोऽर्थः? पदान्तस्य अनुस्वारस्य विकल्पेन परसवर्णः स्यात्। उपरितः स्वीकुर्मः। पदान्तस्य अनुस्वारस्य वा इत्युक्ते विकल्पेन परसवर्णः स्यात्, है ना? पदान्तेन। तर्हि पदान्तपदेन अत्र किं, कुत्र अस्माकं तत्र अत्र भवति? पश्यतु, संघटनं शुद्धम् अथवा अशुद्धं वदतु। संघटनम् अशुद्धम् अथवा शुद्धं? पश्यतु, वदन्तु, वदन्तु। संघट अत्र द्रष्टुं, संतोषः अशुद्धम् अथवा सन्तोषः शुद्धं? किम् अत्र द्वयोः किं शुद्धं? हाँ, उभयं शुद्धं। कथं? वापदान्तस्य इति सूत्रेण। किमर्थम्? अत्र पदं, यतोहि सं यद् उपसर्गम् अस्ति, उपसर्गस्यापि पदसंज्ञा भवति खलु। उपसर्गा, कति उपसर्गाः भवन्ति? 22। ते उपसर्गापि पदमिति पदेन अत्र प्रयुज्यते। अतः एव संघटनमिति लिख्यते तदपि शुद्धं, संघटनमपि शुद्धं। संचय लिख्यते यतोहि अत्र सम् उपसर्गः अस्ति, अत्रापि सम् उपसर्गः, अत्रापि सम् उपसर्गः, अत्रापि सम् उपसर्गः अस्ति। उपसर्गः अस्ति चेत् शुद्धम्, अत्र उपसर्गः नास्ति इति ध्यातव्यम्। अतः यदि अनुवादे एवं लिख्यते चेत् अशुद्धम्, एवं लिख्यते चेत् शुद्धम्। अत्र उपसर्गपूर्वकं किमपि वाक्यं लिख्यते चेत् उभयमपि तत्र शुद्धम् अर्हति। एवं पुनः एकं खरपरे शरी वा विसर्गस्य लोपो वक्तव्यः इति अत्र किं वार्तिकम् अस्ति। अनेन दुस्थितिः भवति, एकं पदं दुस्थितिः। अनेन किं भवति? विसर्गस्य लोपो वक्तव्यः। तर्हि विसर्गस्य लोपो भवति, तर्हि दुस्थिति विसर्गलोपे, है ना? किन्तु वा इत्युक्ते विकल्पेन, विकल्पेन भवति इत्युक्ते दुस्थिति। तर्हि दुस्थिति इति पदमपि शुद्धं, दुस्थिति इत्यपि शुद्धं। पुनः सकारान्तं पदमेतत्, अतः दुस्थितिः इत्यपि शुद्धम्।
इत्युक्ते वयं दुःस्थितिः तत्र त्रीणि पदानि अपि अत्र शुद्धानि सन्ति। सूत्रं किमस्ति अत्र? खर् परे शरि वा विसर्गस्य। तत् एतस्य सूत्रस्य व्याख्याम् इदानीं न करोमि, भवन्तः सर्वे जानन्ति अतएव। पुनः मनःस्थिति उदाहरणान्तरं मनःस्थिति तथैव यदि भवान् मनःस्थिति लिखति चेदपि शुद्धं है न। अत्र किं विसर्गस्य लोपः मनःस्थिति, अत्र विसर्गस्य लोपः नाभवत्। पुनः अत्र सकारः अस्ति, मनः सकारान्तं पदमस्ति, अतः सकारः सकार एव अत्र स्थितः। एवं त्रीणि पदानि अत्र शुद्धानि सन्ति। तथैव निष्प्रियः एवं भवन्तः लिखितुं शक्नुवन्ति। सन्धि विषये तद् अवधातव्यं। पुनः एकम् इतोपि बहु ध्यातव्यं, दत्वा प्रायः अशुद्धं लिखन्ति दत्वा इति। तत्र किं भवति? दत्वा इति अशुद्धं, दत्वा दोदद्घोः इति सूत्रेण दास्थाने दत् आदेश भवति। तर्हि दत् पुनः त्वा इत्यस्य त्वा मेलनेन दत्वा तकारद्वयम् अत्र भवति। अतः दत्वा इत्येव शुद्धम् अस्ति, दत्वा इति न प्रयोक्तव्यः। पुनः एकम् अचोराभ्यां द्वे अनचिच इति सूत्राणामपि बहूनि अत्र कार्याणि भवन्ति। केवलं तत्र उदाहरणानि वदामि। मर्यादा मर्यादा अनयोर्मध्ये किं शुद्धं? उभयं शुद्धं। साधु, मर्यादा अपि शुद्धं मर्यादा अपि शुद्धं, विकल्पेन एतदपि भवति। अर्कः अर्कः, तात्पर्यं तात्पर्यम् इत्यपि शुद्धं है ना। सूत्रं किमस्ति? अचोराभ्यां द्वे अनचिच इति सूत्राणाम् अत्र प्रवृत्तिः अस्ति। अत्र किं शुद्धं? सन्यासी अथवा सन्यासी वदतु, द्वितीयम् अथवा प्रथमं? प्रथमं वाक्यम् अशुद्धं है ना। सम उपसर्गः अस्ति अत्र है ना, सम उपसर्गः न्यासी सन्यासी इत्येव अत्र शुद्धम् अस्ति। अतः भवन्तः यदा अनुवादं करिष्यन्ति तर्हि अत्र ध्यानम् अवश्यं स्यात्। अत्र किं शुद्धं किं वा अशुद्धम् इति प्रथमः द्वितीयः तृतीयः चतुर्थश्च चत्वारि पदानि सन्ति अत्र। अत्र किं शुद्धं किं वा अशुद्धं कोऽपि एकः उत्थाय वक्तुम् अर्हति। नावलोक्यते इति मन्ये। द्वितीयं शुद्धं वा? न केवलं भवतां स्थिति, अस्माकमपि स्थितिः तथैव आसीत् खलु। यथा वयं बेंगलुरु पठितवन्तः, अस्माकमपि स्थितिः तथैव आसीत्। अरे गुरुजी ये क्या, हम तो सब एक जैसा समझ रहे थे, ये तो विषमं भवति प्रायः तथा नास्ति खलु है ना। अत्र किं शुद्धं किं वा अशुद्धम् इति न वक्तुं शक्नोमि। तथापि अहं वच्मि, शृण्वन्तु। पुल्लिङ्गः अशुद्धं, पुंलिङ्गः अशुद्धं। पुल्लिङ्गः पुल्लिङ्गः इति शुद्धम्, अर्थात् वाक्यद्वयं पदद्वयम् अशुद्धं पदद्वयं शुद्धं। कैसे? पश्यन्तु। लकारद्वयं लिखितं चेत् अनुनासिकम् अपि लेखनीयम् है ना। लकारद्वयं पश्यतु, लकारद्वयं लिख्यते चेत् अनुनासिकम् अपि लेखनीयम् इति पुल्लिङ्गः। पुनः अनुस्वारः लिखितः चेत् एक एव लकारः लेखनीयः। केचन विद्वांसः अनुस्वारं विलिख्यापि लद्वयं कुर्वन्ति, तद् अशुद्धं, न लेखनीयं तथा। स्पष्टम्? एवम् अत्र किञ्चित् सन्धि विषये ध्यातव्यम्। अस्तु, इदानीं लेखने योजक चिह्नं द्वितीयं बिन्दु। शीघ्रं गच्छामः, मम वर्षे अल्प एव। लेखने योजक चिह्नं हाइफन कुत्र कुत्र कर्तव्यं कुत्र न कर्तव्यं है ना, 5 निमेषे एव वदामि, शीघ्रं अवगच्छन्ति भवन्तः। योजक चिह्नस्य प्रयोगः कुत्र न स्यात् इति न, कुत्र स्यात् इति पूर्वं है ना, कुत्र स्यात् इति भवन्तः जानन्तु। सर्वप्रथमं भ्रम निवारणार्थं तत्र
योजकपदस्य उपयोगं कुर्वन्तु भ्रमनिवारणार्थं। कथं? कुशासनं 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 कुशा का आसन, कुशायाः आसनं कुशासनं, कुत्सितं शासनम् इति कुशासनम्। अत्र भ्रमः भवति। कुशासनम् अत्र वक्ता किम् अभिप्रेति, तर्हि तस्य भ्रमस्य निवारणार्थं हाइफन् करोतु, तेन स्पष्टता भवति, सारल्यं भवति। तर्हि भ्रमनिवारणार्थं पुनः भूतत्वं, भूतस्य भावं, है न, यत्र भावम् अस्ति भूतत्वम् अपि भवति, भूतत्वम्। अत्र भ्रमनिवारणार्थम् एकवारं हाइफन् करोति चेत् स्पष्टता भवति, ओहो एवं वक्तुम् इच्छति वा इति। द्वितीयं किं? समास स्पष्टतायै, समास की स्पष्टता करने के लिए भी हाइफन लगाना चाहिए, है ना। तत्रापि योजक चिह्नः योजनीयः। कुत्र? पश्यन्तु, एकं वाक्यमस्ति जन्म जरा मृत्यु विनाशनाय इति, किन्तु कदाचित् जन्मज रामृयु रामृत्यु इति केचन वदन्ति। तर्हि तस्य कृते एवं करोतु, जन्म डैश जरा डैश मृत्यु, अनेन स्पष्टं भवति, ओहो भवान् एवं वक्तुम् इच्छति वा। समस्तपदमस्ति, बहु दीर्घमस्ति, तर्हि जन्म जरा मृत्यु इति भिन्नं भिन्नम् अस्ति। एतत् वक्तुं समास स्पष्टतायै अत्र योजकचिह्नस्य प्रयोगं कर्तुं शक्नुमः। भवद्भिरपि तथैव अनुवादे करणीयम्। तृतीयं किं? संधि स्पष्टतायै अपि कुत्रचित् क्रियते। वयं सरल संस्कृतं पठामः खलु, अत्र यदि कुत्रचित् संधि योज्यते चेत् काठिन्यम् अनुभूयते, किञ्चित् संधि न कृत्वा हाइफन् करोति चेत् सारल्यं भवति। कथं? यथा 11:30 वादने, यदि एवं लिखति चेत् उत्तमं भवति। 11:30 वादने इति वदति चेत् क्लेशः भवति खलु। अतः सार्ध इति भिन्नम् एक, किन्तु अत्र संधि न कुर्मः, तर्हि सार्ध इति मध्ये योजकपदं। तथैव पादोन एकवादने, पादोन एकवादने, सपाद 11 वादने, एवं यदि योजकचिह्नं कुर्मः चेत् उत्तमम्। पंक्ति परिवर्तने, भवन्तः जानन्ति खलु, भवन्तः सर्वे लैपटॉप मध्ये लिखन्ति, एका पंक्ति भवति, अनन्तरम् अपरा पंक्ति आगच्छेत्, किन्तु मध्ये वाक्यम् अस्माकं पूर्णं न भवति, तर्हि तस्य बोधनाय वाक्यस्य अन्ते वयं योजकचिह्नं योजयामः। इतः परम् अपरम् एतदेव वाक्यम् अग्रे निरन्तरम् अस्ति इति तत्र स्पष्टनाति। तर्हि वाक्यपरिवर्तने अहम् अत्र उदाहरणं न दत्तवान्। पुनः कथनारम्भे अपि हाइफन् भवति, डैश। कथं? यथा रामः अवदत् अहं वनं गमिष्यामि इति, अत्र अपि वयं डैश इति अथवा हाइफन्, अत्र डैश इत्यपि वदन्ति, हाइफन् इत्यपि वदन्ति। एवं योजकचिह्नस्य प्रयोगः प्रायः एतेषु स्थलेषु भवति। कुत्र न कर्तव्यम् इति आङ्ग्लप्रभावे वयं प्रायः कुत्रचित् कुर्मः। यथा आङ्ग्लभाषायां उच्यते किं? वाइस् प्रिन्सिपल् इति, तर्हि वाइस् अत्र मध्ये डैश क्रियते, अनन्तरं प्रिन्सिपल् क्रियते। तर्हि वयं संस्कृतभाषायामपि तथैव कर्तुं प्रयासं कुर्मः। तर्हि किम्? उप डैश प्राचार्य इति कदाचित् लिखामः, तर्हि अशुद्धमस्ति, तथा न लेखनीयं, है न। उपमन्त्री अथवा उपप्राचार्यः अथवा किमपि, है न। तत्र आङ्ग्लभाषायां यत् वाइस् भवति, तत्र संस्कृतभाषायाम् उपपदेन लिख्यते, किन्तु अत्र मध्ये योजकचिह्नः न कदापि लेखनीयम्। उपसर्गेऽपि कदापि योजकचिह्नं न स्यात्। यथा अनुगच्छति, अनु डैश गच्छति इति न कर्तव्यं। प्रपरश्वः, अत्रापि योजकचिह्नस्य आवश्यकता नास्ति। सुस्वागतम्, अत्रापि डैश न कुर्वन्तु इति निवेदनम्। विशिष्य विशेषणे यदा बोध्यते तत्रापि डैश अत्र हाइफन् न कर्तव्यम्। यथा मातृभाषा, मातृ डैश भाषा अशुद्धम्। हिंदी चलचित्रं, हिंदी अनन्तरं डैश कृत्वा चलचित्रं कुर्मः चेत् अशुद्धम्। सुन्दरबालकः, मध्ये डैश न कर्तव्यम्। विशेष्य विशेषणे कदापि हाइफन् न स्यात् इति ध्यातव्यम्। नय समासे, है ना, नय समासे अपि न स्यात्। अपरिहार्यं, है ना, अपुत्रः इत्यादिषु अपि मध्ये कदापि न कर्तव्यम्। यतो हिंदी भाषायाम् इत्यादिषु भवति खलु,
तर्हि अत्रापि वयं न कुर्मः इति स्पष्टता स्यात्। अस्तु, एवं योजकचिह्ने विषये किञ्चित् अस्माभिः अधीतम्। इदानीं केवलं 15 निमेषाः मम पार्श्वे सन्ति। लेखने समासानाम् अवधानम् अस्मिन् विषये किञ्चित् पठामः। समासः, अत्र समास इति पदस्य को अर्थः? साधु समसनम् इति समासः। समासस्य कति भेदाः सन्ति? हाँ, चत्वारः अपि सन्ति, पञ्च अपि सन्ति, है ना। वैयाकरण सिद्धान्त कौमुद्यां चत्वारः समासस्य भेदाः, पुनः लघु सिद्धान्त कौमुद्यां पञ्च समासस्य भेदाः वर्णिताः। तर्हि तथैव भवितुम् अर्हन्ति। प्राथमिक स्तरे समासः करणीयो न वा इति प्रश्नः अत्र उदेति। तर्हि अत्रापि तथैव उत्तरं यथा संधि विषये मया दत्तः शीघ्रं। प्राथमिक स्तरे समासः न करणीयः, है ना, स्पष्टता। कथं? समासरहिता शैली अपि सारल्यस्य कारणं। ये समासान् न जानन्ति तेपि पठने संभाषणे वा प्रवृत्ताः स्युः। संस्कृतं कठिनम् इत्यस्य दोषापवादस्य संधि समासादीनामपि कारणभूतानि सन्ति। पुनः समासकरणीय एव ये वदन्ति ते संभाषणे समास नियमं नानुसरन्ति। पुनः नैर्भर्यम् अथवा आग्रहो दोषरहित भाषायै स्यात्, न तु संधि समासादीनां प्रयोगाय। कुत्र समासः करणीय इति अस्माभिः अत्र ध्यातव्यम्। यत्र अप्रयत्नेन समासः क्रियते तत्र समस्त शब्दाः तथैव प्रयोक्तव्याः। संधि समासयोः समानं तत्र। कथं? यथा महाराजः, पश्यतु अत्र समासः अस्ति। कः समासः? कथं वदति? महाश्च असौ राजा इति महाराज। प्रधानमंत्री, देवालयः, सर्वत्र समासः अस्ति, किन्तु अयत्न समासः अस्ति। शयन प्रकोष्ठः, मासिक पत्रिका, अत्र समासः सामान्येन प्रयुक्तः अस्ति। पुनः सुदीर्घाणां समस्तपदानां प्रयोगे संस्कृत कवीनां तत्रापि गद्य कवीनां महती आसक्ति अस्ति। यतोहि समास भूयस् लिखितं खलु, समास ओजः समास भूयस्त्वम् एतद् गद्यस्य जीवितं। बाणभट्ट सदृशाः यदि आचार्याः लिखन्ति, वयं तान् पृच्छामः, आचार्य किमर्थं समासं लिखन्ति? तर्हि ते वदन्ति ओजः समास भूयस्त्वम् एतद् गद्यस्य जीवितं। भो, अहं गद्यं लिखामि, गद्यस्य प्राणभूतमस्ति, अतएव लिखामि। किन्तु अहम् अत्र वदामि बाणभट्ट भवतु, केचन यदि अहम् एवं न वदामि यत् बाणभट्टस्य शैली समीचीना नास्ति खलु, तथा कदापि मम अभिप्रायः नास्ति। लिखन्तु, यदि केषाञ्चित् तथा किं नाम योग्यता अस्ति स तथापि कुर्यात्, चिन्ता नास्ति। किन्तु यदि भवतः अनुवादं सर्वे जनाः पठेयुः तर्हि अधिकसमासस्य आवश्यकता तत्र नास्ति इति ध्यातव्यम्। समासे अवधानं किञ्चित् अत्र उदाहरणानि ददामि, किञ्चित् 10 निमेषे एतत् करोमि। पश्यतु, समासे किं किम् अत्र ध्यातव्यम्। बालकः मातरं न उक्त्वा विद्यालयं गतवान्। किं शुद्धं वा? बालकः मातरं न उक्त्वा विद्यालयं गतवान्। बालक माँ को नहीं कह करके विद्यालय गया। तर्हि अत्र समासः अपेक्षितः न वा? अपेक्षितः। किं वाक्यं शुद्धं स्यात्? मातरं साधु बालकः मातरम् अनुक्त्वा विद्यालयं गतवान्। एतस्य कृते अत्र नयसमासः अस्ति, किन्तु नयसमासविषये नयः अत्र अर्थद्वयं, नयः अर्थद्वयं, नय के 2 अर्थ होते हैं। एतत् किञ्चित् ध्यातव्यं। पर्युदासः पुनः प्रसज्य प्रतिषेधः इति। किं पर्युदासः प्रसज्य प्रतिषेधः? किं पर्युदासे नयर्थस्य अप्राधान्यं भवति, किन्तु प्रसज्य प्रतिषेधे नयर्थस्य प्राधान्यं भवति। पुनः पर्युदासे समस्यते, अर्थात नय समासो भवति, नयेन सह समासो भवति, किन्तु प्रसज्य प्रतिषेधे न समस्यते। उदाहरणं पुनः पर्युदासे उत्तरपदेन अन्वयः भवति खलु,
किंतु प्रसज्य प्रतिषेधे क्रियायाम अन्वयः भवति। गुरुजी ये चारों बातें बिल्कुल समझ में नहीं है। तर्हि एकेन वाक्येन भवन्तः अवगन्तुं शक्नुवन्ति। पश्यन्तु, उदाहरणेन ज्ञास्यन्ति। बालः मातरम् अनुक्त्वा विद्यालयं गतवान्। अत्र नयसमासः पर्युदासः अस्ति। अनुक्त्वा, पश्यतु, नयर्थस्य अप्राधान्यम, यहाँ नयर्थ की अनुक्त्वा की प्रधानता नहीं है। पुनः समस्यते, समासोपि अत्र वर्तते अनुक्त्वा इति। उत्तर पदेन अन्वयः, उत्तर पद से अन्वय है, विद्यालय के साथ इसका अन्वय है, क्रिया के साथ नहीं। तथैव बालः विद्यालयं न गतवान्, अत्र न पदस्य प्रयोगः। सारल्येन वदामि चेत् न पदस्य प्रयोगः भवति चेत् प्रसज्य प्रतिषेधः, न पदस्य प्रयोगः न भवति तदर्थे नय समासो भवति, तर्हि पर्युदास इति सरल्येन वयं वक्तुं शक्नुमः। तर्हि बालः विद्यालयं न गतवान् इति, तर्हि नयर्थे अत्र किं कर्तव्यम् अस्माभिरिति, तर्हि अहं समासस्य अवधाने अत्यन्त वदामि। यदि भवान् पूर्वं वाक्यं अत्र अस्ति, मातरं न उक्त्वा विद्यालयं गतवान्, यदि एवं लिखिष्यति, गुरुजी आपने कहा था कि समास नहीं करेंगे तो चलेगा, किंतु अत्र अहं किं वदामि, यदि भवान् एवं लिखिष्यति चेत् न इत्यस्य सम्बन्धः केन सह भविष्यति, गतवान्। तर्हि बालकः मातरम् उक्त्वा न विद्यालयं न गतवान् इति अर्थः आगच्छति भो, तर्हि अनर्थो भविष्यति। अत एव अत्र पर्युदासः अस्ति, अतएव न उक्त्वा इत्यस्य स्थाने अनुक्त्वा इति पदं यदि वयम् अत्र कुर्मः चेत् उत्तमं स्यात्। अस्तु, पुनः मासपर्यन्तम् एतत् कार्यं समाप्तं भविष्यति। हिंदी भाषायाः कश्चित् अनुवादं करोति खलु, महीने तक ये काम समाप्त हो जाएगा, महीने तक ये काम समाप्त हो जाएगा। तो तक शब्द हिंदी भाषायाम् अस्ति, वयं संस्कृत भाषायाम् अनुवादं कुर्मः तर्हि पर्यन्तम् इति पदम् आगच्छति, किन्तु अत्र तथा नास्ति। मासपर्यन्तम् अत्र तद् सा विवक्षा नास्ति। तर्हि किं वक्तव्यं, मासाभ्यन्तरे एतत् कार्यं समाप्तं भविष्यति, एतद् लिख्यते चेत् उत्तमम्। पश्यतु, है ना, इस मास तक समाप्त हो जाएगा, ऐसा नहीं, इस महीने के बाद इस महीने तक समाप्त हो जाएगा। इसका कहने का भाव क्या है कि इस 1 तारीख से 31 तारीख के बीच में हो जाएगा। तो अगर है ना, तो संस्कृत, पश्यतु, हिंदी से संस्कृत में अनुवाद करते समय अक्षरशः अनुवाद नहीं करना है। हिंदी में बिल्कुल सही है, महीने तक काम समाप्त होगा गुरुजी, बिल्कुल सही है, किंतु यदि संस्कृत भाषा अनुवादं कुर्मः चेत् मक्षिका स्थाने मक्षिका न स्थापनीया खलु, नो चेत् तत्र अशुद्धता भविष्यति। कथं, तर्हि मासाभ्यन्तरे एतत् कार्यं समाप्तं भवति। एतदेव विवक्षा अस्ति वक्तुः, सर गुरुजी 1 महीने के अंदर अंदर ये काम हो जाएगा इति। पुनः अग्रे, द्विवेदी महोदयः गृहम् आगमिष्यति। शुद्धम अशुद्धम, द्विवेदी महोदयः गृहम् आगमिष्यति। शुद्धमस्ति, शुद्धमस्ति वा? हाँ, अत्र शुद्धं किम् अस्ति, द्विवेदी इति न स्यात्, द्विवेदी इति ह्रस्व, समासे ह्रस्वं स्यात् इति। यतो हि प्रातिपदिकं किम् अस्ति, वेदिन, वेदिन, द्विवेदिन इति अस्ति। तर्हि समासे किं भवति, सुपो धातु प्रातिपदिकयो इति सुब्लुकि भवति, पुनः न लोपः प्रातिपदिकान्तस्य इति सूत्रेण न लोपो भी भवति खलु। अतएव द्विवेदी इति ह्रस्व, द्विवेदी महोदयः गृहम् आगमिष्यत्। प्रायः वयं तत्र अशुद्धतां कुर्मः। शास्त्री महोदयः, कुछ लोग बड़ी शास्त्री करते हैं, अशुद्धम। शास्त्री परीक्षा, शास्त्री बड़ी करते हैं, अशुद्धम, है ना। शास्त्री कक्षा, अशुद्ध, ह्रस्वः स्यात्, यतो हि शास्त्रीम् इति प्रातिपदिकम् अस्ति। शास्त्री महोदयः, पुनः शर्मा महोदयः, अशुद्धम, यतो हि शर्मा इत्यस्य प्रातिपदिकं किम् अस्ति, शर्मन्, न लोपः प्रातिपदिकान्तस्य इति न लोपो भवति चेत् शर्म इति। शर्म महोदयः, घनपाठी महोदयः, है ना, द्विवेदी महोदयः, त्रिपाठी महोदयः, एवं स्यात्, ह्रस्वः स्यात्, दीर्घः न स्यात् इति समासे अत्र ध्यातव्यम्।
संस्कृतस्य केवलेन एकं वाक्यं स्यात् संस्कृतस्य केवलेन महिमावर्णनेन न किमपि प्रयोजनम् अत्र किम् अशुद्धम् केवलेन शुद्धमस्ति न शुद्धमस्ति एतत् शुद्धमस्ति अत्र बुद्धिः न स्यात् महिमावर्णनेन इति अशुद्धम् अत्र शुद्धं किं स्यात् महिमावर्णनेन इति किमर्थम् अत्र प्रातिपदिकं किम् अस्ति महिमन् अस्ति महिमा इति प्रथमा एकवचने अस्ति खलु समासे कदापि प्रथमा एकवचने न लिख्यते सुपो धातु प्रातिपदिकयोः सुब्लुकि भवति है ना अतः सुलोपो भवति तर्हि महिमा न महिमन् अस्ति न लोपे भवति चेत् महिमवर्णनेन इति अत्र शुद्धम् अस्ति ध्यातव्यम् सीतापत्ये मया धनं दातव्यं पति शब्द चतुर्थी एक वचने किं भवति पत्ते तृतीया एक वचने पत्या चतुर्थी एक वचने पत्ते सीतापत्ये सीतापति के लिए मुझे धन देना है तर्हि किं शुद्धम् पतये किमर्थम् अत्र कारणं कोऽपि वक्ति चेत् मम सन्तोषः आनन्दः स्यात् पति समासे एव को अर्थस्य घी संज्ञक स्यात् साधु अर्थात पति शब्दस्य समासे एव घी संज्ञा स्यात् घी संज्ञा भवति चेत् पति शब्दवत् न भवति खलु पति शब्दः हरिवत् भवति कथं भवति हरिवत् तर्हि हरि चतुर्थी एक वचने किं भवति हरये तथैव सीता पतये एव भवति यतोहि अत्र समासः अस्ति अगर ऐसा बोला जाता पति के लिए धन देना है तो क्या बोलते पत्ते धनं दातव्यं चिंता नास्ति किन्तु सीतापति इति लेखनीयं चेत् सीतापतये इति अस्माभिः लेखनीयम् इति विशिष्टम् अत्र ध्यातव्यम् एकम् इतोपि अद्य संस्कृत छात्राः नाटकं प्रदर्शयिष्यन्ति पश्यतु शुद्धं वा अशुद्धं किम् अत्र अशुद्धम् अस्ति इति वदन्तु शुद्धम् अस्ति संस्कृत छात्रा अत्र तुकागमो भवति केन सूत्रेण साधु भवन्तः विद्वांसः छेच इति सूत्रेण तुकागमः किमर्थम् अकारात् परं पश्यन्तु छेच इति सूत्रं किं वक्ति अकारात् परं यदि छकारो भवति तर्हि नित्यं तुकागमो भवति नित्यम् अकारात् परं नित्यं भवति एव अतः समासे तद् ध्यातव्यं संस्कृत छात्रा इति न स्यात् अद्य संस्कृत छात्रा इति लेखनीयं चकारो अवश्यं भवेत् इति संस्कृत छात्रा है ना अत्र समासः किम् अस्ति संस्कृतस्य छात्राः इति संस्कृत छात्रा किन्तु समासे अत्र तुकागमः भवति इति अस्माभिः ध्यातव्यम् इतोपि एतादृशाः सन्ति यथा विद्यालय छात्राः पुरुष छात्रावासः कुत्रचित् पुरुष छात्रावासः इति लिख्यते अशुद्धं शकारोत्तरवर्ती अकारः अस्ति पुनः अग्रे छकारो अस्ति छे परे तुकागमः स्यात् श्चुत्वं स्यात् तर्हि पुरुष छात्रावासः इति भवति तथैव श्वेतच्छत्रं प्रियछात्राः इत्यपि तथैव भवति किन्तु कदाचित् आ भवति चेत् किं कुर्मः है ना इत्युक्ते छकारात् पूर्वं यदि आकारो भवति चेत् किं कुर्मः तर्हि विकल्पः अस्ति तर्हि भवतां पार्श्वे विकल्पः अस्ति भवन्तः कुर्वन्तु न कुर्वन्तु तुकागमः भवताम् अस्ति तत्र चिन्ता नास्ति है ना किन्तु अकारात् परं यदि छकारो आगच्छति चेत् अवश्यमेव करणीयम् इति ध्यातव्यम् कार्यक्रमे एकम् इतोपि वाक्यं कार्यक्रमे संस्कृतज्ञाः आसन् तदितरापि आसन् अत्र अशुद्धि का कार्यक्रमे संस्कृतज्ञाः आसन् तदितराः अपि आसन् अहं वदामि यतोहि मम वर्षसमयः न्यूनः अस्ति है ना तत्र पश्यतु तदितराः अत्र समासः अस्ति तस्मात् अथवा तेभ्यः इतराः इति तदितराः इतर शब्दः सर्वनाम शब्दः अस्ति खलु सर्वनाम शब्दः कथं चलति इतरः इतरौ
इतरः न इतरे सर्वः सर्वौ सर्वे तर्हि तदितरे इति भवति कार्यक्रमे संस्कृतज्ञाः आसन् तदितरे अपि आसन् तदितरे इति वक्तव्यं तदितराः न वक्तव्यम् ये छोटी छोटी गलतियां प्राय हमारे अनुवादों में होती है इसलिए आपको इसकी तरफ इंगित किया जा रहा है इतोपि समासे किं ध्यातव्यं पश्यतु तस्य शिक्षकस्य रमेशः इति नामकः पुत्रः आसीत् इति वदन्ति जनाः है ना यदि वयं कदाचित् कथां लिखामः तर्हि एतदागच्छति रमेशः इति नामकः पुत्रः आसीत् अशुद्धं कथं शुद्धं किम् आसीत् रमेश नामकः पुत्रः आसीत् इति वक्तव्यम् रमेशः नाम यस्य सः रमेश नाम पुनः क प्रत्ययोऽपि भवति अत्र कप प्रत्ययोऽपि भवति तेन रमेश नामकः इति समासो भवति खलु रमेश नामकः इति भिन्नम् अस्ति अत्र समासः एव नास्ति तर्हि कप प्रत्यय किमर्थं है ना रमेशो इति नाम्नः इति वक्तुं शक्नुमः किन्तु रमेश नामकः इति शब्दस्य प्रयोगं करोति चेत् समासः स्यात् अतएव रमेश नामकः पुत्रः आसीत् रमेश नाम इत्यपि वक्तुं शक्नुवन्ति है ना कप तत्र कप प्रत्ययस्य अभावे रमेश नाम इत्यपि भवति स्पष्टं पश्यतु एकं कार्यं कार्यकर्तारः लघु लघु कार्याणि कुर्वन्ति छोटे छोटे काम करते हैं हिंदी भाषा में वदामः छोटे छोटे कार्य करते हैं तो संस्कृत भाषा में अपि वयं किं कुर्मः लघु लघु कार्याणि कुर्वन्ति छोटे छोटे तर्हि लघु लघु इति न वक्तव्यं खलु संस्कृत भाषायाम् अत्र अशुद्धमस्ति तर्हि किं वक्तव्यं है ना लघूनि कार्याणि कुर्वन्ति इत्येव वक्तव्यम् है ना यदि तत्र विप्साः करणीया चेत् योजन तत्र विभक्ति योजनात् परं कुर्वन्तु खलु लघूनि लघूनि कार्याणि कुर्वन्ति एतद् वदतु लघु लघु कार्याणि अत्र अशुद्धम् अस्ति एवमेव जनाः वदन्ति स्व स्व कार्यं कुर्वन्तु अशुद्धं किं वक्तव्यं हाँ या तो स्वं कार्यम् अथवा स्वकार्यम् अथवा स्वं स्वं कार्यम् इत्यपि वक्तुं शक्नुवन्ति अथवा स्वानि स्वानि कार्याणि कार्याणि बहुवचने स्यात् स्वानि कार्याणि इत्यपि वक्तुं शक्नुमः दीर्घ दीर्घ वाक्येषु अशुद्धं दीर्घेषु वाक्येषु इति भिन्न भिन्न कार्यक्रमाः अशुद्धं न वक्तव्यं किं वक्तव्यं भिन्न भिन्न भिन्नाः कार्यक्रमाः अथवा भिन्नाः कार्यक्रमाः तत्र आसन् इति वदन्तु खलु भिन्न भिन्न कार्यक्रमाः न वक्तव्यम् उदारचेतः स दीनानां साहाय्यं करोति उदारचेतः अशुद्धम् अस्ति उदारं चेतः यस्य सः उदारचेतः किन्तु उदारचेतः न भवति एतद् भवति उदारचेताः सकारान्त पुल्लिङ्गः अस्ति उदारचेताः इति भवति अथवा क प्रत्ययेन उदारचेतस्कः इति भवितुम् अर्हति पति पत्नी नगरम् अगच्छताम् अशुद्धं पति पत्न्यौ पति च पत्नी च इति पति पत्न्यौ यथा रामश्च लक्ष्मणश्च किं राम लक्ष्मणौ तद्वदेव पति च पत्नी च पति पत्न्यौ नगरम् अगच्छताम् एकं महत्वपूर्णं प्रत्येकस्य शब्दस्य प्रयोगं कुर्वन्ति प्रायः जनाः किन्तु अशुद्धम् अस्ति प्रत्येकस्य जनस्य इति अशुद्धम् अस्ति अहमपि कदाचित् संभाषणे कदाचित् मुखात् आगच्छति प्रत्येकस्य इति शब्दम् अशुद्धम् अस्ति किं स्यात् तर्हि प्रत्येकस्य किम् एकं प्रत्येकं शुद्धं प्रत्येकस्मात् शुद्धं प्रत्येकेन शुद्धं प्रत्येकस्मिन् शुद्धम् एतस्य कृते त्रीणि सूत्राणि सन्ति खलु अत्र अतो नाव्यै भावाद् अतोऽं त्वपञ्चम्याः तृतीया सप्तम्योर्बहुलम् अतोऽं इति एकम् इतोपि सूत्रमस्ति भवतु अनेन यदि आपको बोलना है प्रत्येक व्यक्ति का तो प्रत्येकस्य जनस्य इति अशुद्धं तर्हि किं वक्तव्यं प्रत्येकं जनस्य इति वदति चेत् अशुद्धं प्रत्येकस्य इति अशुद्धं प्रत्येकं जनस्य प्रत्येक नगर में प्रत्येकस्मिन् नगरे इति वक्तुं शक्नोति चिन्ता नास्ति प्रत्येकं नगरे इत्यपि वक्तुं शक्नोति मध्यरात्रौ इति अशुद्धं मध्यरात्रौ मध्यरात्रि में इति अशुद्धं मध्यरात्रे इति भवति है ना अत्र समासः भवति रात्रि शब्दस्य
एकं सूत्रमस्ति अह सर्वैकदेश संख्यात पुण्याच्च रात्रेः इति सूत्रमस्ति। अनेन किं भवति खलु मध्य इति एकदेशः अस्ति खलु पूर्वः मध्यः अपरः इति भिन्न भिन्न देशः भवति। अतः एकदेश मध्य इति एकदेशः अस्ति अतः मध्यरात्रः इति भवति। रात्रः अकारान्त पुल्लिङ्गः भवति मध्यरात्रे इति सप्तमी एकवचने। मध्यरात्रौ पुनः मध्यरात्रे इति सर्वम् अहोरात्रं सर्वरात्रः मध्यरात्रः पूर्वरात्रः अधररात्रः इति एतत् एव सिद्ध्यते। अस्तु पुनः नवरात्रम् अत्र नपुंसकलिङ्गे भवति संख्यातपूर्वं रात्रं क्लीबम् इति लिंगानुशासने उक्तं। संख्या पूर्व यदि आपके है रात्रि शब्द के पहले तो क्लीबम तो नपुंसकलिंगे तत्र प्रयुक्तव्यं। तर्हि तदर्थम् एकरात्रं द्विरात्रं नवरात्रं नवरात्रि शब्द अशुद्धम् अस्ति नवरात्रि अशुद्धं नवरात्रम् इति पदमत्र शुद्धमस्ति। अस्तु समयेनैव समाप्यते अद्य तावदेव उक्त्वा विरमामि। सर्वे प्राप्तः एकवारं पश्यतु भवत्परिसरतः ये सर्वे अत्र कार्यशालायाः कृते आगतवन्तः ते सर्वे अत्र उपस्थिताः वा न वा इति। उपस्थिताः सर्वे? अस्तु तावत् अन्तिमं सत्रं वर्तते एतत् भोजनात् पूर्वं। यः बुभुक्षितः वर्तते सः अध्येतुं कथं शक्नोति न वा? तर्हि अपि यूयं सर्वे बुभुक्षितः। क्षुधा मां बाधते इति भगवदज्जुकीयम् इति एकं प्रसनं वर्तते। तत्र शिष्यः अस्ति सः सर्वदा एवमेव वदति क्षुधा मां बाधते क्षुधा मां बाधते। तर्हि मया तत् पात्रं नाटितमासीत् एकादशी कक्षायां। अधुनापि तदेव वदामि क्षुधा माम् अधुनापि बाधते इति। क्षुधा मां बाधते इति तु सरलमानकसंस्कृतं। चिन्ता नास्ति। क्षुधा मां बाधते सर्वे अवगन्तुं शक्नुवन्ति। बाधते इति न वक्तव्यं क्षुधया पीडितोऽहम्। बाधते इति न सरलमानकं संस्कृतम्। अस्तु तर्हि अस्मिन् सत्रे अस्माभिः अधिकं न अध्येतव्यं किमपि कार्यं करणीयमस्ति किञ्चित्। सिद्धान्तपक्षतः अस्माभिः नैके अंशाः अद्य यावत् अधीताः पठिताः। प्रयोगपक्षस्य किं किञ्चित् कार्यं कृतम् उत बहु किमपि कृतं वा न वा? अरे एषा परीक्षा नास्ति संवादः अपेक्षितः। अत्र कोऽपि अनुवादः कृतः अद्य कृतः खलु? प्रथमे दिने एका परीक्षा दत्ता। यः अपि किमपि कृतं किं कृतम्? अनुवादार्थं किमपि दत्तमासीत्? कोऽपि आयासः कृतः तद्विषये? जानामि अधुना। तर्हि भवन्तः अधुना अहं ज्ञातुम् इच्छामि यत् अनुवादसमये का समस्याः भवद्भिः अनुभूताः। एतत् कार्यं सरलं तु न वर्तते। का समस्याः भवद्भिः अनुभूताः तस्य लेखनं कुर्मः। अत्र वदतु। शब्दानां चयनं। प्रथमं तावत् शब्दानां चयनं। शब्दानां चयनमिति शब्दः तु ज्ञातः
नैके शब्दाः तत्र उपलब्धाः तेषु कस्य चयनम् इति वा एषा एव समस्या इतोपि अन्या कापि शब्दविषये समस्या अनुभूता एकैकम् शब्दस्य अर्थः किञ्चित् स्पष्टीकरोतु अर्थः न ज्ञातः एव आसीत् श्रुतभाषायाः शब्दस्य अर्थः न ज्ञातः आसीत् इति समस्या यः शब्दः दत्तः तत्र तस्य शब्दस्य कः अर्थः तत्र कः योजनीयः इत्यस्य अपि च एवमेव शीघ्रं मनसि न आगच्छति नाम किं यत् तत्र लिखितं भवति श्रोतभाषायाः श्रोतभाषायां यत् सत्यं लिखितं भवति तत् मनसि शीघ्रं न आगच्छति यद् लिखितमस्ति तस्य आशयः कः तद् न अवगम्यते शीघ्रम् इति तथा न तस्य तर्हि एषा समस्या लक्षितभाषाविषये वर्तते भवतः समस्या लक्षितभाषा एषा अपरा समस्या शब्द विषय उचितं ननु लक्षितभाषायाः कः शब्दः प्रयोक्तव्यः तत् अनुक्षणं मनसि न आयाति तत्र नैके शब्दाः तेषु कस्य शब्दस्य चयनम् अत्र करणीयम् एषा समस्या शब्दानां चयनम् इतोपि शब्दस्य कस्मिन् अर्थे प्रयोगः इति एवमस्ति लक्षितभाषायां शब्दः तु प्राप्तः कस्मिन्नपि पाठ्ये लिखितः तत्र सः कस्मिन् अर्थे प्रयुक्तः इति विषये सम्भ्रमः अपि च अनुवादे कथं योजनीयः सः कस्मिन् अर्थे योजनीयः इति विषये सम्भ्रमः एषा अपि समस्या साधु अन्यत् किं शब्दानां विषये साधु शब्द प्रयोगः अन्यत् किमपि शब्दानां विषये अस्तु शब्दानां चयन विषये एताः सर्वाः समस्याः प्रायः सर्वैः अनुभूताः वाक्यरचना विषये किमपि धातूनां क्रियापद विषये वदति भवती विशेषतः धातुरूपाणि कथं प्रयोक्तव्यानि इति एव समस्या अस्तु अन्यत् किमपि शब्दविषये यथा धातुरूपाणि तथैव सुबन्तं कथं प्रयोक्तव्यम् मिसाल
एवं किं कर्तव्यं? क्लिष्ट शब्द अन्ततः इति भाषायां ये शब्दाः केचन शब्दाः एवं वर्तन्ते येषां कृते लक्षितभाषायां तत्र पैरेलल वर्ड प्रतिशब्दः न प्राप्यते एव। उचितः प्रतिशब्दः न उपलब्धः एव। अस्तु, वाक्यरचना विषये काश्चन समस्याः अस्य मार्जनं करोमि। आवश्यकता कदाचित् प्लस मध्ये प्लस ऐड भविष्यति द्वितीय अस्तु, हाँ, वाक्य वाक्यं वाक्य निर्माणं वा अस्मिन् विषये कापि समस्या? दैर्घ्यं श्रोतभाषायां वाक्यस्य दैर्घ्यं सत्यं कदाचित् वाक्यम् अति दीर्घं भवति, कदाचित् तत्र समास बाहुल्यं वर्तते, वाक्यरचना अतीव क्लिष्टा भवति, एषा अपि समस्या। अन्यत् किमपि? अस्तु, शनैः शनैः मनसि कदाचित् अधुना समस्या निवारणाय उपायः के, तस्य चिन्तनम् अस्माभिः करणीयम्। अयं विषयः अस्ति अस्य सत्रस्य। किं साधनं वर्तते? शब्दानां विषये याः सर्वाः समस्याः अस्माभिः चर्चिताः, तस्य निवारणाय साधनरूपं किम्? शब्दाः कुत्र प्राप्यन्ते? शब्दकोशः, आंग्लभाषया डिक्शनरी इति उच्यते। वस्तुतः डिक्शनरी इति तु नाम प्रचलितशब्दः, शास्त्रे तदर्थम् अन्या एका संज्ञा वर्तते। कोश इति शब्दस्य प्रतिशब्दः सा लेक्सिकॉन इति। लेक्सिकॉन अथवा कोशः, शब्दकोशः इति एकं महत्वपूर्णं साधनमस्ति भाषायाः अध्ययनस्य, उपयोजनस्य च। अनुवादः इति उपयोजितं क्षेत्रमस्ति एकं। भाषायाः संज्ञानस्य उपयोजनस्य च अतीव महत्वपूर्णं साधनं वर्तते शब्दकोशः। शब्दकोशः भिन्न भिन्न प्रकारकः, परन्तु तस्य चर्चा अत्र न करणीया। अनुवादार्थं शब्दकोशस्य उपयोजनं कथं कर्तुं शक्यते तदेव पश्यामः। अहम् अत्र शब्दद्वयं लिखामि, यथा शब्दकोशे दीयते तथा वयं सर्वे तत् दृष्ट्वा तद्विषये किञ्चित् स्पष्टीकरणं कुर्वन्तु इति मम इच्छा।
कः अस्ति शब्दः उच्चैः अकर्मकारिन् तस्य अर्थः दत्तः अस्ति अस्यां भाषायाम् एवं विवेचनं यत्र क्रियते सः शब्दकोशः द्वैभाषिक शब्दकोशः इति उच्यते बाइलिंगुअल डिक्शनरी इति उच्यते परन्तु शब्दकोशः सर्वदा बहुभाषिकः द्वैभाषिकः एव अस्ति इति न मोनोलिंगुअल शब्दकोशः अपि वर्तते कोऽपि जानाति उदाहरणम् अमरकोश नामलिंगानुशासनम् शब्दकल्पद्रुमः वाचस्पत्यम् तथापि शब्दकल्पद्रुमः नामलिंगानुशासनम् इत्यनयोः भेदः भवति स्वरूपं भिन्नं तयोः न वा तद्विषये अत्र चर्चा न करणीया तर्हि अयं द्वैभाषिकः शब्दकोशः अस्ति संस्कृतशब्दस्य आङ्ग्लभाषायाः अर्थः अत्र प्रदत्तः एतौ द्वौ भिन्नौ शब्दौ उत एक एव शब्दः एक एव शब्दः परं यदि एक एव शब्दः तर्हि शब्दकोशे द्विवारं दत्तः अस्ति कथं प्रदत्तः अस्ति द्विवारं लेक्सिकल एंट्री इति उच्यते लेक्सिकल एंट्री नाम तस्य उपस्थापनं द्विवारं कृतमस्ति शब्दकोशे कथमिव पश्यामः अन्यत् किमपि लिखामि एषापि एका लेक्सिकल एंट्री एव नाम स्थाणु इति शब्दः एवं उपस्थापितः तस्मिन्नेव शब्दकोशे यत्र अकर्मकारिन् इति शब्दः द्रष्टुं शक्यते अकर्मकारिन् इति शब्दस्य कः अर्थः यः कार्यं न करोति सः अकर्मकारी एक एव अर्थः यः दुष्टं कार्यं करोति सः अपि अकर्मकारी अत्र अकर्मकारिन् इति अर्थेन शब्दः प्रयुक्तः अत्र हाइफन इति विषये चर्चा जाता गते सत्रे परंतु अग्रिमे उपस्थापने भिन्नेन एव अर्थेन शब्दः प्रयुक्तः अधुना वक्तव्यं ननु एतौ द्वौ भिन्नौ शब्दौ उत एक एव शब्दः एक एव शब्दः परम् अर्थद्वयम् इति अस्तु फॉर्म एक एव परं कंटेंट भिन्न स्थान विषये भवतः कः अभिप्रायः तस्यापि
भिन्नः अर्थः उत एक एव अर्थः? अ रॉक इत्यस्य कः अर्थः संस्कृतेन? पाषाण। अ पिलर, स्तंभ। एन एपिथेट ऑफ शिवा, भगवतः शिवस्य कृते अपि अयं पर्यायवाची शब्दः विशेषणमस्ति शिवस्य, मूर्ति इति अर्थे। एते भिन्नः अर्थः उत एक एव अर्थः? भिन्नः अर्थः, परं शब्दस्य नाम तस्य उपस्थापनम् अनेन मार्गेण न कृतं। यथा अकर्मकारी इति शब्दः उपस्थापितः तथा स्थाणु इति शब्दः न उपस्थापितः। शब्दकोशः तु समानः। कथमिव? एतादृशी समस्या भवद्भिः अनुभूता स्यात् अनुवादसमये, न वा? का एषा समस्या वस्तुतः? अत्र को भेदः? स्पष्टीकरोतु। मया प्रथमे सत्रे उक्तमासीत् यत् भाषायाः संज्ञानस्य भिन्नः स्तरः, तत्र एकः स्तरः वर्तते अर्थस्य सम्यक् ज्ञानम्। अर्थस्य सम्यक् ज्ञानम् इति किं? शब्दानां परस्पर सम्बन्धः वर्तन्ते, तेषां सम्यक् ज्ञानम् इति अर्थस्य सम्यक् ज्ञानम्। यदि अनुवादः करणीयः तर्हि कस्य शब्दस्य कः अर्थः, अपरेण शब्देन सह तस्य शब्दस्य अर्थस्य च कीदृशः सम्बन्धः, अस्य सुष्ठु चिन्तनम् आवश्यकम्। शब्दानां परस्पर सम्बन्धः विविधाः सन्ति। वयम् अस्माकं कृते ये सुपरिचिताः तेषु एकः अस्ति समानार्थकः शब्दः। उदाहरणं तावत् दातव्यम्। समानार्थकः शब्दः संस्कृतेन जलं, वारी, नामलिङ्गानुशासने एवमेव सर्वं दत्तमस्ति। नामलिङ्गानुशासनम् इति समानार्थकशब्दानां कोशः, सूची। विरुद्धार्थकशब्दाः अपि सन्ति। उदाहरणमेकं दातव्यम्। सुजनः। सुजनः इत्यस्य विरुद्धम् अर्थं जनयति इति कः शब्दः? न वा? समानार्थके शब्दे किं भवति? द्वौ भिन्नौ शब्दौ, शब्दरूपे भिन्ने, परम् अर्थः तु एक एव, समानः एव। अवगतम्? एषा स्थितिः शक्यते वा? एतद् भवितुम् अर्हति वा? शब्दः तु एक एव, परं भिन्नः अर्थः, अर्थद्वयं वा नैके अर्थः, तदेव दृश्यते अत्र। अकर्मकारी शब्दः तु एक एव, परं द्वौ अर्थौ। स्थाणु शब्दः तु एक एव, परं कतिपयः अर्थः, त्रयः अर्थः। तर्हि एवमपि भवितुम् अर्हति भाषायां, न केवलं संस्कृतभाषायां, सर्वासु एव भाषासु। फॉर्म सेम, शब्दरूपम् एकमेव, परं
अर्थः भिन्नः तत्र किञ्चित् सूक्ष्मतया अधुना विचारणीयम् अकर्मकारे स्थाणु इत्यत्र कः भेदः कदाचित् किं भवति परस्पर संबंधिनः भिन्नः अर्थः ये सन्ति तेषु परस्पर संबंधः वर्तते कदाचित् ये भिन्नः अर्थाः सन्ति तेषु कोऽपि सम्बन्धः नास्ति यथा अकर्मकारी यह कार्यमेव न करोति यह दुष्टं कार्यं करोति भिन्नः अर्थः परस्पर सम्बन्धः तथा कोऽपि नास्ति एकं सुगमम् उदाहरणं ददामि आङ्ग्लभाषया बैंक इति आङ्ग्लभाषया शब्दः प्रयुज्यते अनुवादसमये अयं शब्दः आगतः बैंक I will meet you at bank आङ्ग्लभाषया संस्कृतेन अनुवादः करणीयः कथं क्रियते अनुवादः I will meet you at the bank कोऽपि वदेत् अतीव सुगमं खलु सुगम संस्कृतेन अनुवादः करणीयः I will meet you at the bank भवान् वदतु आम् अहं बैंक मध्ये मिलामि उपविश्य अयं सरलं मानकं च संस्कृतं वा सरलं कदाचित् भवेद् वा न वा मानक संस्कृतं तु नास्ति कोऽपि अन्यः अरे लघुवाक्यमस्ति एतत् अहं कोशे अन्तर्गत्वा कोशे मिलामि इति अस्तु इतोपि अहं कोशागारे मिलामि अस्तु अहं कोशागारे मिलामि अयमेव अर्थः अहं नद्याः तटे मिलितुम् इच्छामि कापि बालिका लिखति एवं बालिका यदि लिखति प्रायः प्रथमा एव अर्थः अपेक्षितः कोशागारे मिलामि इति अस्तु तर्हि नद्याः तटः अत्र अर्थयोः कोऽपि परस्पर सम्बन्धः अस्ति वा न वा कोऽपि सम्बन्धः नास्ति एवमेव अत्र भवितुमर्हति अस्य कृते होमोनीम्स् यथा समानार्थकाः सन्ति सिनोनिम्स इति उच्यते आङ्ग्लभाषया तथैव होमोनीम्स वर्तन्ते नाम अर्थद्वयं परस्पर सम्बन्धः नास्ति स्थाणु इत्यत्र किं भवति रॉक पिलर एपिथेट ऑफ शिव आचार्यः नरसिंह महोदयः वेदान्तिनः ते कदाचित् वक्तुं शक्नुवन्ति अर्हन्ति वा किमर्थं स्थाणु इति विशेषणं शिवस्य कृते उपयुज्यते केन अर्थेन
स्थिरं किमपि न वा? स्तम्भः इत्यस्य कृते स्थाणु इति किमर्थम् उच्यते? अचलम्। अपि च राक् तत्रापि अचलत्वं दृश्यते। तर्हि अत्र ये त्रयः अर्थाः प्रदत्ताः तेषु कोऽपि परस्परसम्बन्धः वर्तते वा न वा? वर्तते। अयम् अपरः प्रकारः शब्दसम्बन्धः। पॉलीसीम्स इति उच्यते। पॉलीसीम्स, पॉलीसेमी इति कः सम्बन्धः? एक एव शब्दः, भिन्नः अर्थः, परम् अर्थेषु परस्पर सम्बन्धः वर्तते। होमोनिमी, एक एव शब्दः, एकमेव समानमेव शब्दरूपम्, अर्थभिन्नत्वं, परम् अर्थेषु कोऽपि परस्पर सम्बन्धः नास्ति। अवगतं सर्वम्? अधुना भवता कदापि शब्दकोशः अनया दृष्ट्या अधीतः, दृष्टः वा? दृश्यते चेत् अनुवादकार्ये तस्य किमपि प्रयोजनं स्यात् वा न वा? अस्य ज्ञानस्य उपयोजनं किम् अस्ति अनुवादे? श्रोतभाषायां वाक्यं पठितं, कोऽपि विशिष्ट शब्दः तत्र प्रत्युह इव जातः। अरे किमिदम्? अस्य कः अर्थः? शब्दकोशम् उद्घाट्य द्रष्टव्यम्। दृश्यते चेत् एवं तस्य क्लिष्टं स्वरूपं ज्ञायते अस्माभिः। प्रायः बहुधा यः शब्दः प्रदत्तः अस्ति, स्थापितः अस्ति शब्दकोशे, तस्य नैके अर्थाः प्रदत्ताः। तेषाम् अर्थाणां परस्पर सम्बन्धः कः अस्ति तद् द्रष्टव्यम्। पुनः मूलपाठ्यम् आगत्य पठित्वा एतेषु अर्थेषु कः अर्थः अत्र स्वीकरणीयः तस्य चिन्तनं करणीयम्। तेन कदाचित् स्पष्टता भवति। अयम् अंशः अवगतः? कापि पृच्छा अस्मिन् विषये? अस्तु, अग्रे गत्वा यदा यदा वयं सर्वे शब्दकोशं पश्यामः तदा तदा प्रत्येकं शब्दः कथं प्रदत्तः अस्ति, तस्य के भिन्नः अर्थाः तत्र दत्ताः, तेषां परस्पर सम्बन्धः कः तद् द्रष्टव्यम्। अयं नाम अभ्यासः एव। अभ्यासः इति पौनःपुन्यं। पुनः पुनः शब्दकोशः द्रष्टव्यः। अनुवादकार्ये तस्य महत् प्रयोजनम् अस्ति। अग्रिमः प्रश्नः, संस्कृतेन यदि अनुवादः करणीयः, संस्कृतात् आङ्ग्लभाषायां वा अनुवादः करणीयः, प्रादेशिकभाषायां वा अनुवादः करणीयः, कः शब्दकोशः द्रष्टव्यः? कथयन्तु भवन्तः। भवद्भिः तु अद्य एव अनुवादकार्यं कृतमस्ति। सर्वमेव स्वप्रतिभया न कृतम् इति मे विश्वासः। तर्हि शब्दकोशः तु दृष्टः वा न वा? कः शब्दकोशः? चिन्तयन्तु। संस्कृतडिक्शनरी.org इति एका लिंक वर्तते, तत्र गत्वा। अस्तु, अहम् अधुना शब्दकोशः कथं द्रष्टव्यः तस्य केवलं
एकः अंशः मया कथितः तत्र बहु ज्ञातव्यमस्ति, अनेकशास्त्रं बहु वेदितव्यम्, अल्पश्च कालो बहवश्च विघ्नाः न वा? वयं साक्षात् शब्दकोशान् एव पश्यामः। ग्रन्थालये गमनं न आवश्यकं। तदर्थं वयं सर्वे 21तमे शतके तन्त्रज्ञानयुगे AI युगे विचरामः, तर्हि अत्र स्थित्वा अपि शब्दकोशस्य आवेक्षणं शक्यमस्ति। तत्र एकम् अतीव उपयुक्तं साधनमस्ति, अल्पश्च कालो बहवश्च विघ्नाः इति न्यायेन, यत्र बहु किमपि एकस्मिन्नेव स्थाने उपलभ्यते। कथं करणीयं बे? इतः इतः नदन्ति कार्यं करोति पूर्वं गुरुजी एतदपि अधुना क्रमेण आह्वयामि अधुना निश्चितं वयं प्रयोगं कुर्मः भवति चेत् उत्तमं, नो चेत् अपायते। शुरू है ना? शॉर्ट्स पे जाके ओपीएस पे ये कंप्यूटर ओपन हो जाता है, इसमें कर लो। ओके, अस्तु। तर्हि तत्र विदेशेषु संस्कृतस्य बहु अध्ययनं क्रियते। कलोन् इति विश्वविद्यालयः वर्तते, कलोन् इति। तत्र संस्कृतशब्दकोशाणां महत् कार्यं जातमस्ति। कलोन् डिजिटल संस्कृत लेक्सिकॉन इति नाम्ना प्रसिद्धं। डिजिटल लेक्सिकॉन, लेक्सिकॉन इति कोशः, संस्कृत लेक्सिकॉन संस्कृत शब्दकोशः, डिजिटल संस्कृत लेक्सिकॉन डिजिटल माध्यमेन उपलब्धः कलोन् इति स्थानस्य नामधेयम्। द्रष्टुं शक्यते वा? कलोन् डिजिटल संस्कृत डिक्शनरीस्। अद्य यावत् संस्कृत भाषा संबंधिनः ये बहुभाषिकः द्वैभाषिकः वा कोशः निर्मितः, ते सर्वे अत्र एकस्मिन् एव स्थाने उपलभ्यन्ते। कालानुक्रमेण तत्र सजेशन् अस्ति वा चयनस्य कृते? अयं योग्यः आप्टे। किमर्थं? प्रायः सर्वे संस्कृत आंग्ल भाषा शब्दकोशेषु आप्टे महोदयस्य शब्दकोशमेव उपयुज्यते। मोनियर् विलियम्स् इति प्रख्यातेषु अन्यतमः वर्तते। हाँ, कोऽपि कठिनः शब्दः वक्तव्यः न। हाँ,
षष्कुली इति पश्यामस्तावत् किं भवति क्योटो हार्वर्ड रोमन यूनिकोड अत्र तु कर्तुं न शक्यते न एवं कुर्मः अत्र देवनागरी फॉन्ट एव न उपलब्धः अक्ष इति एकः शब्दः कोऽपि पठेत् वा यत् लिखितमस्ति एक्सेल एक्सिस wheel card the beam of a balance or string which holds the pivot of the beam इति एकः अर्थः स्नेक अपरः अर्थः लैटिट्यूड कॉलर बोन टेम्पोरल बोन मेजर एते सर्वे अर्थाः अक्ष इति शब्दस्य एतानि सर्वाणि पॉलीसीम्स सन्ति पॉलीसीम्स परं अस्य शब्दस्य भिन्नः अर्थः अपि अयं शब्दः भिन्नेन संपूर्णतया भिन्नेन अर्थेन अपि संस्कृतपाठ्येषु युक्तः सः अर्थः नंबर 2 इत्यस्य अर्थः लेक्सिकल एंट्री एव भिन्ना अवगम्यते वा लेक्सिकल एंट्री एव भिन्ना यथा अकर्मकारी इत्यत्र कृतमासीत् a die of gambling अक्षसूक्तं वर्तते ऋग्वेदे प्रथमं तावत् अक्ष इति चक्रस्य अक्षः भिन्नः अर्थः a die of gambling इतोपि भिन्नः अर्थः an organ of sense नयनम् केवलं मोनियर विलियम्स इति शब्दकोशे एतत् सर्वं शब्द विषये द्रष्टुं शक्यते अत्र कलोन डिजिटल संस्कृत लेक्सिकॉन इत्यत्र नैके शब्दकोशाः उपलब्धाः या कापि समस्या स्यात् तस्य निवारणं निश्चयेन भवितुम् अर्हति यत्र भवन्तः उपविष्टः तत्रैव ग्रन्थालय गमनस्य आवश्यकता नास्ति एतदस्ति संस्कृत आंग्ल शब्दकोश विषये तत्र केचन विशिष्टाः शब्दकोशाः अपि सन्ति स्पेशलाइज्ड डिक्शनरी इति इंडेक्स टू द नेम्स इन महाभारत इंडेक्स द पुराण इंडेक्स पुराणेषु भिन्नेषु पुराणेषु ये शब्दाः आगतः तेषां सर्वेषां सूची पुराण इंडेक्स पुराणिक एनसाइक्लोपीडिया महाभारत कल्चरल इंडेक्स अपि एतेषु किमपि अनुवाद कार्यार्थम् उपयुक्तं भवेत् वा
अतीव उपयुक्तं भवेत्। संस्कृतेन यदा अनुवादः करणीयः तर्हि न केवलं शब्दस्य ज्ञानम् आवश्यकं, न केवलं शब्दरूपस्य ज्ञानम् आवश्यकं, तस्य के भिन्नः अर्थः, विशिष्ट संदर्भेषु केन अर्थेन शब्दः प्रयुक्तः, एतत् सर्वमपि ज्ञातव्यं। तदर्थम् एन्साइक्लोपीडिया इति शब्दकोशस्य अन्यतमः प्रकारः अस्ति, सः द्रष्टव्यः। पारिभाषिक शब्दानां कोशः तु इतोपि भिन्नः। एन्साइक्लोपीडिया इत्यत्र किं भवति, तस्य शब्दस्य ये सन्दर्भाः सन्ति भिन्न भिन्न। यथा अक्षय इति शब्दः ऋग्वेदे एकेन अर्थेन प्रयुक्तः, तस्य सन्दर्भः कः वर्तते, परं कालिदास साहित्ये अपरेण एव अर्थेन प्रयुक्तः, तत्र कः सन्दर्भः वर्तते, तद् विस्तरेण यत्र दीयते सः एन्साइक्लोपीडिया अस्ति। अधुना 5 निमेषाणामेव समयः, 5 निमेषेषु समापयामि। शब्दानां संशोधन विषय, अर्थनिश्चिति विषय, एतत् साधनम् उपयुक्तं। शब्द निर्माण विषय किं करणीयं, कदाचित् शब्दस्य विशिष्ट धातोः यद् रूपम् अस्माभिः प्रयुक्तमस्ति तत् उचितम् उत न, तद्विषये आशंका वर्तते मनसि। कदाचित् तद् धातोः रूपमेव निर्मातुं वयं न शक्नुमः, तदा किं करणीयम्, अन्यदेकं साधनम् अस्ति। अयं शब्दः श्रुतपूर्वः, किमिदं, किमिदं, हैदराबाद विद्यापीठेन निर्मितं साधनमेकम् अनुवादार्थम् अस्य अतीव महत्त्वं वर्तते इति मम अनुभवः। यथा तत् कोशाः तु सन्ति एव, अत्र पश्यामस्तावत् पदविश्लेषिका। कमपि धातुं कथयतु यः विशिष्टः क्लिष्टः किञ्चित्, तस्य धातुरूपाणि न सुगमानि। अस्तु, शक्नुयाम शक्नुयाम इत्यत्र साधु प्रयोगः कः, उभयमपि साधु न वा? अतीव एतत्तु नाम शालेयं व्याकरणम्। तत्र किं स्वीकृतम् आसम् अस्माभिः? आयट्रान्स् एव। Yes. अत्र कर्तुं न शक्यते। अस्तु, किं भवति एकवारं कैपिटल करने ना आकार अहं न कैपिटल कर्तुम् इच्छामि, तथापि करोमि। अस्तु, अत्र किं द्रष्टुं शक्यते, धातुरूपं यदि अत्र टाइप कृतं, धातु अपि यदि अत्र टाइप कृतः, तस्य सर्वाणि रूपाणि
दशलकारेषु द्रष्टुं शक्नुमः। उपयोगः भवेत् वा न वा? महान् उपयोगः स्यात्। कदाचित् अग्रिमे सत्रे एकवारं देवनागरी माध्यमेन टैप् कृत्वा दर्शयामि। संसाधनी इति एकम् अतीव उपयुक्तं साधनं।